मित्रों नमस्कार। आज हम महाकवि कालिदास विरचित मेघदूतम के पूर्व मेघ का मूल पाठ पढ़ेंगे। यह मूल पाठ आपको प्रारंभ से लेकर अंत तक सुनना है और रोज सुनना है। इससे आपके लिए परीक्षा में बहुत सुविधा होगी, प्रश्नों को करने में परफेक्शन आएगा और ज़्यादातर प्रश्न जो कि मूल पाठ में से बनते हैं उनको करने में आप समर्थ हो जाओगे। तो आइए मित्रों प्रारंभ करते हैं। कश्चित् कांता विरह गुरुणा स्वाधिका रात्प्रमत्तः शापे नास्तं गमित महिमा वर्षभोग्येण भर्तुः यक्षश्चक्रे जनकतनया स्नान पुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु तस्मिन् नद्रौ कतिचिदबला विप्रयुक्तः स कामी नीत्वा मासान् कनकवलयभ्रंशरिक्तप्रकोष्ठः आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुं वप्रक्रीडा परिणत गज प्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरः कौतुकाधानहेतोरन्तर्वाष्पश्चिरमनुचरो राजराजस्य दध्यौ मेघालोके भवति सुखिनोऽप्यन्यथा वृत्तिचेतः कण्ठाश्लेषप्रणयिनिजने किं पुनर्दूरसंस्थे प्रत्यासन्ने नभसि दयिता जीवितालम्बनार्थी जीमूतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिं स प्रत्यग्रेहे कुटजकुसुमैः कल्पितार्घाय तस्मै प्रीतः प्रीतिप्रमुखवचनं स्वागतं व्याजहार धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघः सन्देशार्थः क्व पटुकर्णैः प्राणिभिः प्रापणीयः इत्युत्सुक्याद्दपरिगणयन् गुह्यकं स्तं ययाचे कामार्ता हि प्रकृतिकृपणाश्चेतना चेतनेषु जातं वंशे भुवनविदिते पुष्करावर्तकानां जानामि त्वां प्रकृतिपुरुषं कामरूपं मघोनः तेनार्थित्वं त्वयि विधिवशात् दूरबन्धुर्गतोऽहं याचामोघवरमधिगुणे नाधमे लब्धकाम सन्तप्तानां त्वमसि शरणं तत्पयोदप्रियायः सन्देशं मे हरधनपति क्रोधविश्लेषितस्य गन्तव्या ते वसतिरलका नाम यक्षेश्वराणां बाह्योद्यानस्थितहर्षिरश्चन्द्रिका धौत्यहर्म्या त्वामारूढं पवनपदवीं मुद्गृहीतालकान्तः प्रेक्षिष्यन्ते पथिकवनितः प्रत्ययादाश्वसत्यः कः सन्नद्धे विरहविधुरां त्वय्युपेक्षेत जायां नैषादन्योऽप्यहमिव जनो यः पराधीनवृत्तिः मन्दं मन्दं नुदति पवनश्चानुकूलो यथा त्वां वामश्चायं नदति मधुरं चाथकस्ते सगन्धः गर्भाधानक्षणपरिचयान्नूनमाबद्धमालाः सेविष्यन्ते नयनसुभगं खेभवन्तं बलाकाः तां चावश्यं दिवसगणना तत्परामेकपत्नीं मव्यापन्नां मे विहतगतिर्द्रक्षसि भ्रातृजायाम् आशाबन्धः कुसुमसदृशं प्रायसो यङ्गनानां सद्यः पाति प्रणयिहृदयं विप्रयोगेरुणद्धि कर्तुं यच्च प्रभवति महीं मुच्छिलीन्ध्रामवन्ध्यां तच्छ्रुत्वा ते श्रवणसुभगं गर्जितं मानसोत्काः आकैलासाद्विषकिसलयच्छेदपाथेयवन्तः सम्पत्स्यन्ते नभसि भवतो राजहंसाः सहायाः आपृच्छस्व प्रियसखममुं तुङ्गमालिङ्ग्यशैलं वन्द्य हि पुंसां रघुपतिपदैरङ्कितं मेखलासु काले काले भवति भवतो यस्य संयोगमेत्य स्नेहव्यक्तिश्चिरविरहजं मुञ्चतो बाष्पमूष्णाम् मार्गं तावत् शृणु कथयतस्त्वत्प्रयाणानुरूपं सन्देशं मे तदनु जलद श्रोष्यसि श्रोत्रपेयं खिन्नः खिन्नः शिखरिषुपदं न्यस्य गन्तासि यत्र क्षीणः क्षीणः परिलघुपयः स्रोतसां चोपभुज्य अद्रेः शृङ्गं हरति पवनः किंस्विदित्यन्मुखीभिः दृष्टोत्साहश्चकितचकितं मुग्धसिद्धाङ्गनाभिः स्थानाद्दस्मात् सरसनिचुलादुत्पतोदङ्मुखः खं
दिङ्नागानां पथि परिहरन् स्थूलहस्तावलेपान् रत्नच्छाया व्यतिकर इव प्रेक्षमे तत्पुरस्ताद् वल्मीकाग्रात् प्रभवति धनुष्खण्डमाखण्डलस्य येन श्यामं वपुरतितरां कान्तिमापत्स्यते ते बर्हेणैव स्फुरितरुचिना गोपवेशस्य विष्णोः त्वय्या यत्तं कृषिफलमिति भ्रूविलासानभिज्ञैः प्रीतिस्निग्धैर्जनपदवधूलोचनैः पीयमानः सद्य क्षीरोत्कषणसुरभिः क्षेत्रमारुह्यमालं किञ्चित् पश्चाद्व्रजलघुगतिर्भूय एवोत्तरेण त्वामासारप्रशमितवनोपप्लवं साधुमूर्ध्ना वक्षत्तध्वश्रमपरिगतं सानुमान्नाम्रकूटः न क्षुद्रोऽपि प्रथमसुकृतापेक्षया संश्रयाय प्राप्ते मित्रे भवति विमुखः किं पुनर्यस्तथोच्चैः छन्नोपान्तः परिणतफलद्योतिभिः काननाम्रैस्त्वय्यारूढे शिखरमचलः स्निग्धवेणीसवर्णे नूनं यास्यत्यमरमिथुनप्रेक्षणीयामवस्थां मध्ये श्यामस्तन इव भुवः शेषविस्तारपाण्डुः स्थित्वा तस्मिन् वनचरवधूभुक्तकुञ्जे मुहूर्तं तोयोत्सर्गद्रुततरगतिस्तत्परं वर्त्मतीर्णः रेवां द्रक्षस्सुपलविषमे विन्ध्यपादे विशीर्णां भक्तिच्छेदैरिव विरचितां भूतिमङ्गे गजस्य तस्यातिक्तैर्वनगजमदैर्वासितं वान्तवृष्टिर्जम्बूकुञ्जप्रतिहतरयं तोयमादाय गच्छेः अन्तः सारं घनतुलयितुं नानिलः सक्षति त्वं रिक्तः सर्वो भवति हि लघु पूर्णता गौरवाय नीपं दृष्ट्वा हरितकपिशं केसरैरर्धरूढैराविर्भूत प्रथममुकुलः कन्दलीश्चानुकच्छं जग्ध्वारण्ये स्वधिकसुरभिं गन्धमाघ्राय चोर्व्यः सारङ्गास्ते जललौमुचः सूचयिष्यन्ति मार्गम् अम्बोबिन्दुग्रहणचतुरांश्चातकान् वीक्षमाणः श्रेणीभूतः परिगणनया निर्दिशन्तो बलाकाः त्वामासाद्य स्तनितसमये मानयिष्यन्ति सिद्धः सोत्कम्पानि प्रियसहचरी सम्भ्रमालिङ्गितानि उत्पश्यामि द्रुतमपि सखे मत्प्रियार्थं यासोः कालक्षेपं ककुभसुरभौ पर्वते पर्वते ते शुक्लापाङ्गैः सजलनयनैः स्वागतीकृत्य केका प्रत्युद्यातः कथमपि भवान् गन्तुमासुव्यवस्येत् पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैर्नीडारम्भैर्गृहबलिभुजां माकुलग्रामचैत्याः त्वय्यासन्ने परिणतफलश्यामवनजम्बूवनान्तः सम्पत्स्यन्ते कतिपयदिनस्थायि हंसादशार्णः तेषां दिक्षु प्रथितविदिशा लक्षणां राजधानीं गत्वा सद्यः फलमविकलं कामुकत्वस्य लब्ध्वा तीरोपान्तस्तनितसुभगं पास्यसि स्वादु यस्मात् सभ्रूभङ्गं मुखमेवपयो वेत्रवत्याश्चलोर्मि नीचैराख्यं गिरिमधिवसे तत्र विश्रामहेतोस्त्वत्सम्पर्कात् पुलकितमिव प्रौढपुष्पैः कदम्बैः यः पण्यस्त्रीरतिपरिमलोद्गारिभिर्नागराणां मुद्दामानि प्रथयति शिलावेश्मभिर्यौवनानि विश्रान्तः सन् व्रजवननदीतीरजातानि सिञ्चन् उद्यानानां नवजलकणैर्यूथिका जालकानि गण्डस्वेदापनयनरुजाक्रान्तकर्णोत्पलानां छायादानात् क्षणपरिचितः पुष्पलाविमुखानां वक्रः पन्था यदपि भवतः प्रस्थितश्चोत्तराशां सौधोत्सङ्गप्रणयविमुखो मास्मभूरुज्जयिन्यः विद्युद्दामस्फुरितचकितैस्तत्र पौराङ्गनानां
लोलापाङ्गैर्यदि न रमसे लोचनैर्वञ्चितोऽसि विचिक्षोभस्तनितविहगश्रेणिकाञ्चीगुणायः सर्सर्पन्त्यः स्खलितसुभगं दर्शिता वर्तनाभे निर्विन्ध्यायः पथिभवरसाभ्यन्तरः सन्निपत्य स्त्रीणां माद्यं प्रणयवचनं विभ्रमो हि प्रियेषु वेणीभूतप्रतनुसलिला सावती तस्य सिन्धुः पाण्डुच्छाया तटरुहतरुभ्रंशिभिर्जीर्णपर्णैः सौभाग्यं ते सुभगविरहावस्थया व्यञ्जयन्ति कार्शं येन त्यजति विधिना सत्त्वयोवोपपाद्यः प्राप्यावन्तीन्नुदयनकथा कोविदग्रामवृद्धान् पूर्वोद्दिष्टां मनुसरपुरीं श्रीविशालां विशालां स्वल्पीभूते सुचरितफले स्वर्गिणां गां गतानां शेषैः पुण्यैर्हृतमिव दिवः कान्तिमत्खण्डमेकम् दीर्घीकुर्वन् पटुमदकलं कूजितं सारसानां प्रत्यूषेषु स्फुटितकमला मोदमैत्रीकसायः यत्र स्त्रीणां हरति सुरतग्लानिमङ्गानुकूलः क्षिप्रावातः प्रियतम इव प्रार्थनाचाटुकारः हारांस्तारांस्तरलगुटिकान् कोटिशः शङ्खसूक्तिः सस्पश्यामान् मरकतमणीन्नुन्मयूखप्ररोहान् दृष्टवाश्यां विपणिरचितान् विद्रुमाणां च भङ्गान् संलक्षन्ते सलिलनिधियस्तोयमात्रावशेषाः प्रद्योतस्य प्रियदुहितरं वत्सराजोत्रजर्रे हैमं तालद्रुमवनमभूदत्र तस्यैव राज्यः अत्रोद्भ्रान्तः किल नलगिरिस्तम्भमुत्पाट्यदर्पाद् इत्यागन्तून् रमयति जनो यत्र बन्धूनभिज्ञः पत्रश्यामा दिनकरहयस्पर्धिनो यत्र वाहः शैलोदग्रात् त्वमिव करिणो वृष्टिमन्तः प्रभेदात् योद्धाग्रण्यः प्रतिदशमुखं संयुगे तस्थिवांसः प्रत्यादिष्टाभरणरुचयश्चन्द्रः सव्रणाङ्कैः जालोद्गीर्णैरुपचितवपुः केशसंस्कारधूपैर्बन्धुप्रीत्या भवनशिखिभिर्दत्तनृत्योपहारः हर्मिस्वस्यः कुसुमसुरभिः स्वध्वगे खेदं न एथा लक्ष्मीं पश्यन् ललितवनिता पादरागाङ्कितेषु भर्तुः कण्ठच्छविरतिगणैः सादरं वीक्षमाणः पुण्यं यायास्त्रिभुवनगुरोर्धामचण्डीश्वरस्य धूतोद्यानं कुवलयरजो गन्धिभिर्गन्धवत्यास्तोयक्रीडा निरतयोति स्नानतिक्तैर्मरुद्भिः अप्यन्यस्मिन् जलधर महाकालमासाद्यकाले स्थातव्यं ते नयनविषयं यावदत्येति भानुः कुर्वन् सन्ध्या बलिपटहतां शूलिनः श्लाघनीयाम् आमन्त्राणां फलमविकलं लप्स्यसे गर्जितानां पादन्यासैः कुरणितरसिना तत्र लीलावधूतैः रत्नच्छाया खचितबलिभिश्चामरैः क्लान्तहस्तः वेश्यास्त्वत्तो नखपदसुखान् प्राप्य वर्षाग्रबिन्दून्नामोक्षन्ते त्वयि मधुकरश्रेणिदीर्घान् कटाक्षान् पश्चादुच्चैर्भुजतरुवनं मण्डलेनाभिलीनः सान्ध्यं तेजः प्रतिनवजपा पुष्परक्तं दधानः नृत्यारम्भे हरपशुपतेर्रार्द्रनागाजिनेच्छां शान्तोद्वेगस्तिमितनयनं दृष्टभक्तिर्भवान्या गच्छन्तीनां रमणवसतिं योषितां तत्र नक्तं रुद्धालोके नरपतिपथे सूचिभेद्यस्तमोभिः सौदामन्या कनकनिकषस्निग्धया दर्शयोर्वि तोयोत्सर्गस्तनितमुखरो मास्मभूर्विक्लवास्तः तां कस्यांश्चित् भवनवल्लभो सुप्तपारावतायां नीत्वा रात्रिं चिरविलसनात् खिन्नविद्युत्कलत्रः
दृष्टे सूर्ये पुनरपि भवान् वाहये दध्वशेषम् मंदायन्ते न खलु सुहृदाम् अभ्युपेतार्थे कृत्यः तस्मिन् काले न सलिलं योषितां खण्डितानां शान्तिं नेयं प्रणयिभिरतो वर्त्मभानोऽस्त्यजाशु प्रालेयास्त्रं कमलवदनात् सोऽपि हर्तुं न लिन्यः प्रत्यावृत्तस्त्वैकररुधिः स्यादनल्पाभ्यसूयः गम्भीरायाः पयसि सरितश्चेतसि वप्रसन्ने छायात्मापि प्रकृतिसुभगे लप्स्यते ते प्रवेशम् तस्मादन्यः कुमदविशदान्यर्हसि त्वं न धैर्यान् मोघीकर्तुं चटुलशफरोद्वर्तनप्रेक्षितानि तस्या किञ्चित् करघृतमिव प्राप्तवानीरशाखं नीत्वा नीलं सलिलवसनं मुक्तरोधोनितम्बम् प्रस्थानं ते कथमपि सखे लम्ब्यमानस्य भावी ज्ञाता स्वादो विवृतजगनां को विहातुं समर्थः त्वन्निश्चन्दोच्छवसितवसुधा गन्धसम्पर्करम्यः स्रोतोरन्ध्रध्वनितसुभगं दन्तिभिः पीयमानः नीचैर्वाश्यत्तुपजिगमिषोर्देवपूर्वं गिरिं ते शीतो वायुः परिणमयिता काननोदुम्बराणाम् तत्र स्कन्धं नियतवसतिं पुष्पमेघीकृतात्मा पुष्पासारैः स्नपयितुं भवान् व्योमगङ्गाजलार्द्रै रक्षाहेतोर्नवशशिबिरता वासवीनां चमूनां मत्यादित्यं हुतवः मुखे संभृतं तद्धि तेजः ज्योतिर्लेखावलैगलितं यस्य बर्हं भवानी पुत्रप्रेम्णा कुवलयदलप्रापिकर्णे करोति दौतापाङ्गं हर्षशिरुचा पावकेस्तं मयूरं पश्चाद्दग्निग्रहणगुरुभिर्गर्जितैर्नर्तयेथः आराध्यैनं शरवणभवं देवमुल्लङ्घिताध्वा सिद्धद्वन्द्वैर्जलगणभयाद्वीणिभिर्मुक्तमार्गः व्यालम्भेथः सुरभितनया लम्भजां मानयिष्यन् स्रोतो मूर्त्या भुवि परिणतां रन्ति देवस्य कीर्तिम् त्वय्या दातुं जलमवनते शान्गिणो वर्णचोरैस्तस्याः सिन्धो पृथुमपि तनुं दूरभावात् प्रवाहं प्रेक्षिष्यन्ते गगनगतयो नूनमावर्ज्य एका मुक्ता गुणमिव भुवः स्थूलमध्येन्द्रनीलम् तामुत्तीर्य व्रजपरिचित भ्रूलता विभ्रमाणां पक्ष्मोत्क्षेपादुपरि विलसत्कृष्णसारप्रभाणां कुन्दक्षेपानुगममधुकर श्रीमुषाम् आत्मबिम्बं पात्रीकुर्वन् दशपुरवधू नेत्रकौतूहलानाम् ब्रह्मावर्तं जनपदमथ छायया गाहमान क्षेत्रं क्षत्रप्रधनपिशुनं कौरवं तद्भजेथः राजन्यानां शितसरशतैर्यत्र गाण्डीवधन्वा धारापातैस्त्वमिव कमलान्यभ्यवर्षन्मुखानि हित्वा हालामभिमतरसां रेवती लोचनाङ्कां बन्धुप्रीत्या समरविमुखोल्लाङ्गलीयाशिषेवे कृत्वा तासामभिगममपां सौम्य सारस्वतीनां मन्तः शुद्धस्त्वमपि भविता वर्णमात्रेण कृष्णः तस्माद् गच्छेरनुकनखलं शैलराजावतीर्णां जहनो कन्यां सगरतनयस्वर्गसोपानपङ्क्तिं गौरीवक्त्रभ्रुकटिरचना या विहस्यैव फेनैः शम्भो केशग्रहणमकरोदिन्दुलग्नोर्मिहस्ता तस्याः पातुं सुरगज इव व्योम्नि पश्चादलम्बी त्वं चेदच्छस्फटिकविशदं तर्कयेस्तिर्यगम्भः संसर्पन्त्या सपदि भवतः स्रोतसी छाययासौ स्यादस्थानोपगतयमुना सङ्गमेवाभिरामा आसीनानां सुरभितशिलं नाभिगन्धैर्मृगाणां तस्या एव प्रभवमचलं प्राप्य गौरं तुषारैः वक्षःसध्वस्रमविनयने तस्य शृङ्गे निषण्णः
शोभां शुभ्र त्रिनयन वृषोत्खातपङ्कोपमेयम् तं चेद्वायौ सरति सरलस्कन्धसङ्घट्टजन्म बाधे तोल्काक्षपितक्षमचमरी बालभारोदवाग्निः अर्जस्येनं शमयितुमलं वारिधारासहस्रैर् आपन्नार्ति प्रशमनफलः सम्पदो युत्तमानाम् ये सन्नम्भोत्पतनरभसः स्वाङ्गभङ्गाय तस्मिन् मुक्ताध्वानं सपदि सर्वः लङ्घयेयुर्भवन्तम् तान् कुर्वीथास्तुमुलकरका वृष्टिपातावकीर्णान् केवा स्युः परिभवपदं निष्फलारम्भयत्नः तत्र व्यक्तं दृशति चरणन्यासमर्धेन्दुमौलेः सस्वत्सिद्धैरुपचितबलिं भक्तिनम्रपदीयः यस्मिन् दृष्टे करणविगमादूर्ध्वमुद्धूतपापः कल्पिष्यन्ते स्थिरगणपदप्राप्ते श्रद्दधान शब्दायन्ते मधुरमलिनैः कीचकाः पूर्यमाणः संरक्ताभिस्त्रिपुरविजयो गीयते किन्नरीभिः निर्रादस्ते मुरज इव चेत कंदरेषु ध्वनिः स्यात् संगीतार्थो ननु पशुपतेस्तत्र भावी समग्रः प्रालेयाद्रेरुपतटमतिक्रम्यतांस्तान् विशेषान् हंसद्वारं भृगुपति यशो वर्त्मयन् क्रौञ्चरन्ध्रम् तेनोदीचीं दिशमनुसरेत्तिर्यगायामशोभि श्यामः पादो बलिनियमनाभ्युत्ततस्यैव विष्णोः गत्वा चोर्ध्वं दशमुखभुजोत्सवासितप्रस्थसन्धे कैलासस्य त्रिदशवनिता दर्पणस्यातिथिस्या शृङ्गोत्थ्रायैः कुमुदविशदैर्योवितत्यस्थितिखं राशीभूतः प्रतिदिनमिव त्र्यम्बकस्याट्टहासः उत्पश्यामि त्वयि तटगते स्निग्धभिन्नाञ्जनाभे सद्यः कृतद्विरदशनाच्छेदगौरस्य तस्य शोभामद्रे स्तिमितनयन प्रेक्षणीयाम्भवित्रीं मंसन्यस्ते सति हलभृतो मेचके वाससीवः हित्वा तस्मिन् भुजगवलयं शम्भुना दत्तहस्ता क्रीडाशैले यदि च विचरेत् पादचारेण गौरी भङ्गी भक्त्या विरचितवपुः स्तम्भितान्तर्जलौघः सोपानत्वं कुर्मणितटारोहणायाग्रयायि तत्रावश्यं वलयकुलिशोद्घट्टनोद्गीर्णतोऽयं नेष्यन्ति त्वां सुरयुवतयो यन्त्रधारागृहत्वं ताभ्यो मोक्षस्तव यदि सखे धर्मलब्धस्य न स्यात् क्रीडालोलः श्रवणपरुषैर्गर्जितैर्येस्ता हेमाम्भोजप्रसविसलिलं मानसस्याददानः कुर्वन् कामं क्षणमुखपटप्रीतिमैरावतश्च धुन्वन् कल्पद्रुमकिसलयान्नंशुकानीव वातैर्नानाचेष्टैर्जलदललितैर्निर्विशेषस्तं नगेन्द्रम् तस्योत्सङ्गे प्रणीन इव स्रस्तगङ्गादुकूलां न त्वं दृष्ट्वा न पुनरलकां ज्ञास्यसे कामचारिन् यावः काले वहति सलिलोद्गारमुच्चैर्विमाना मुक्ता जालग्रथितमलकं कामिनी वाभ्रवृंदम। मित्रों, इसे बार बार सुने, बिल्कुल परफेक्शन आ जाएगा। परीक्षा में कोई कठिनाई नहीं होगी। क्यों? क्योंकि परीक्षा में मूल श्लोकों में से ही प्रश्न बनते हैं, इसलिए थोड़ा सा ध्यान देवें। इसे बार बार सुने। धन्यवाद।